देवीमाहात्म्यं, दुर्गासप्तशती, शक्रादिस्तुतिर्नाम चतुर्थोऽध्यायः। कालाभ्राभां कटाक्षैर्हरिकुलभयदां मौली बद्धेन्दुरेखां शङ्खचक्रं कृपाणं त्रिशकमपि करैर्रुद्वहन्तीं त्रिनेत्रं सिंहस्कन्धाधिरूढां त्रिभुवनाखिलं तेजसा पूरयन्तीं ध्यायेद्दुर्गां जयाक्षां त्रिदशपरिवृतां सेवितां सिद्धिकामैः। ऋषिर्उवाच शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टुवुः प्रणतिनम्रा शिरोधरां सा वाग्भिः प्रहर्षफल्गोद्गमचारुदेह देव्याय ततमिदं जगदात्मशक्त्या निहशेषदेवगणशक्तिसमूह मूर्त्या तामम्बिका अखिलदेवमहर्षिपूज्यां भक्त्या नताः स्मा विधातु शुभानिशानः। यस्याः प्रभावमतुलं भगवान् अनन्तो ब्रह्महरच्च नहि मक्तुमलं बलं च सा चण्डिकाखिल जगत्परिपालनाय नाशया चाशुभभयस्य मतिं करोतु। या श्रीः स्वयं सुकृतिनां भवेष्य लक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां त्वां नताः स्मा परिपालय देवी विश्वं। किं वर्णयाम तव रूपमञ्चित्य मे तत् किञ्चातिवीर्यमसुरक्षयकारि भूरि किं चाहवेषु चरितानि तवद्भुतानि सर्वेषु दिव्यसुरदेवगणादिकेषु केतुः समस्तजगतां त्रिगुणापि दोषैः नग्नायसे हरिहराधिभिरव्यपारा सर्वाश्रयाखिलमिदं जगदं सभूतम् अव्याहृता हि परमा प्रकृतिस्त्वमाध्या यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मुखेषु देवी स्वाहासि वै पितृगणस्य च तृप्तिहेतु रुच्चार्यसे त्वमत एव जनैः स्वदा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षादिभिर्मुनिभिरस्त समस्तदोषैर्विद्यासि सा भगवती परमा हि देवी। शब्दात्मिका सुविमलर्घ्यजुषां निधानं मुद्गीध रम्यपदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्तासि सर्वजगतां परमार्तिहन्त्री मेधासि देवि विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरसनौरसङ्गा श्रीः कैटभारिहृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत् सहासममलं परिपूर्णचन्द्र बिम्बानुकारी कनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहृतमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भ्रुकुटी कराळ मुद्यच्च शङ्खसदृशच्छवि यन्न सज्जः प्राणान् मुमोच महिषस्तदतीव चित्रम्। कैर्जीव्यते हि कुपितान्तकदर्शनेन। देवी प्रसादपरमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि। विज्ञातमेतदधुनैव यदस्तमेव तत् नीतं बलं सुविपुलं महिषासुरस्य। ते सम्मता जनपदेषु धनानि तेषां तेषां यशांसि न च सीदति धर्मवर्गः। धान्यस्त एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवती प्रसन्ना। धर्म्याणि देवी सकलानि सदैव कर्माणि न्यात्यधृतः प्रतिदिनं सुकृती करोति। स्वर्गं प्रयाति च ततो भवती प्रसादा लोकत्रयोऽपि फलदाननुदेवि तेन। दुर्गा स्मृता हरसि भीतिमशेषजन्तोः स्वस्त्यैः स्मृता मतिमतीव शुभां ददासि। दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणया सदार्धचित्ता। येभिर्हतैर्जगदुपैति सुखं तदैते कुर्वन्तु नाम नरकाय चिराय पापम्। सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवी। दृष्ट्वैव किं न भवती प्रकरोति भस्म सर्वसुरनारिषु यत्प्रहिरोणिषि शस्त्रम्। लोकान् प्रयान्तु रिपवो हि शस्त्रपूता इत्थं मतिर्भवति तेष्वहितेषु साध्वी। खड्गप्रभानिकरविस्फुरणैस्तदुग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणां यन्नागता विलयमंसुमदिदिन्दुखण्डा। योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलम्। रूपं तथैतदविचिन्त्यम् अतुलं यमन्यैः वीर्यं च हन्तृहृतदेव पराक्रमाणां वैरिषवपि प्रकटितैव दयात्वमेत्थम्। केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र। चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयोऽपि। त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा। नीता दिवं रिपुगणा भयमप्यपास्तम् अस्माकमुन्मदसुरारिभवं नमस्ते। शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टाश्वानेन नः पाहि चापद्यानि स्वनेन च। प्राच्यं रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे। ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी। सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यन्तघोराणि त्रैरक्षास्मां तथा भुवम्। खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः। ऋषिर्उवाच एवं स्तुता सुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तदा गन्धानुलेपनैः। भक्ता समस्यैतश्री शरैर्दिव्यैर्धूपैः सुधूपिता। प्राह प्रसादसुमुखे समस्तान् प्रणतान् सुरान्। देव्युवाच व्रियतां त्रिदशाः सर्वे यतस्मत्तोऽभिवाञ्छितं भवत्या कृन्तं सर्वं न किञ्चिदवशिष्यते। यदयं निहतः शत्रुरस्माकं महिषासुरः। यदि चापि वरोदेयस्त्वयास्माकं महेश्वरी। संस्कृता संस्कृता त्वं नो हिं स्थेदाः परमापदः। यच्छमर्थ्यः स्तवैरेभिस्त्वं शोष्यत्यमलानने। तस्य वितर्दिवै भवेर्धनदारादि सम्पदाम्। वृद्धये स्मृतप्रसन्ना त्वं भवेधाः सर्वदाम्भिके। ऋषिर्उवाच इति प्रसादिता देव्यैर्जगतोर्धे तदात्मनः। तथेत्युक्त्वा भद्रकाली बभूवान्तहिता नृपा। इच्छेत तत्खदितं भूपा सम्भूता सा यथा पुरा। देवी देवशरीरोभ्यो जगत्प्रयहितैषिणी। पुनश्च गौरी देहात् सा समुद्भूता यथाभवत्। वधया दुष्टदैत्यानां तथा शुम्भनुशुम्भयोः। रक्षणाय च लोकानां देवानाम् उपकारिणी। तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते। ह्रीं ॐ। जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्या शुक्रादिस्तुतिर्नाम चतुर्थोऽध्यायः समाप्तम्। आहुति ह्रीं जयन्ती साङ्गायै सायुधायै सशक्तिकायै सपरिवारायै सवाहनायै श्रीमहालक्ष्म्यै लक्ष्मी बीजाधिष्ठायै महा आहुतिं समर्पयामि। नमः स्वाहा।